पूज्यमानवासी नमः। पादं पूजयामि। कृतिकृदारूढाय नमः। गुल्फं पूजयामि। क्रियाशक्तिस्वरूपण्ये नमः। जानुं पूजयामि। कर्मप्रेररूपाय नमः। कटिं पूजयामि। कल्पदाय नमः। हृदयं पूजयामि। भक्तार्चमन्ये नमः। शरणं पूजयामि। अनुराध्यायुधाय नमः। बाहुं पूजयामि। विग्रहानुग्रहदक्षाय नमः। कण्ठं पूजयामि। वलस्याय नमः। मुखं पूजयामि। जगद्वर्तकारकाय नमः। नासिकां पूजयामि। भक्तानुग्रहशीलिन्ये नमः। नेत्रं पूजयामि। चन्द्रपुण्ये नमः। कर्णौ पूजयामि। चन्द्रशेखराय नमः। शिरं पूजयामि। लोहालङ्कृते नमः। सर्वाङ्गाणि पूजयामि। अदा शक्तिपूजा। ॐ उच्चाटने शक्तियुताय नमः। ॐ श्री वाराहीदेव्ये नमः। उच्चाटने शक्तियुताय नमः। श्री वाराहीदेव्ये नमः। ॐ श्रेष्ठशक्तियुताय नमः। ॐ वाराहीदेव्ये नमः। ॐ षोडशशक्तियुताय नमः। श्री वाराहीदेव्ये नमः। ॐ मारणे शक्तियुताय नमः। श्री वाराहीदेव्ये नमः। मारणेसि शक्तियुताय नमः। ॐ श्री वाराहीदेव्ये नमः। सेविताय नमः। श्री वाराहीदेवी नमः। भीष्म सेविताय नमः। श्री वाराहीदेवी नमः। त्रासनी सेविताय नमः। वाराहीदेव्ये नमः। त्रासी सेविताय नमः। श्री वाराहीदेव्ये नमः। कंपनी सेविताय नमः। वाराहीदेव्ये नमः। ॐ कंपनी सेविताय नमः। श्री वाराहीदेव्ये नमः। आज्ञानवती सेविताय नमः। श्री वाराहीदेवी नमः। आज्ञानवती सेविताय नमः। श्री वाराहीदेवी नमः। वस्तुजातेश्वरी सेविताय नमः। श्री वाराहीदेवी नमः। ॐ सम्पादनीश्वरी सेविताय नमः। श्री वाराहीदेव्ये नमः। ॐ सर्वसम्पादनीश्वरी सेविताय नमः। श्री वाराहीदेवी नमः। षोडशसेविताय नमः। श्री वाराहीदेवी नमः। अथ अष्टोत्तरपूजां च करिष्ये। ॐ वाराहीदेव्ये नमः। ॐ किरिचक्रधारूढाय नमः। सिद्धसंहारकारिणे नमः। दुर्गाय नमः। अनाथाय नमः। ॐ महाउज्ज्वलाय नमः। ॐ हरायुधाय नमः। अत्रे नमः। अनिरुद्धाय नमः। भक्तार्तिसाधनाय नमो नमः। ॐ भक्तार्तिसाधनाय नमः। मुसलायुधस्वपिने नमः। सर्वन्दने नमः। कान्ते नमः। गुरुवन्दने नमः। कामप्रदाय नमः। भवत्यै नमः। भक्तशत्रुवासिने नमः। कुरूपाय नमः। महालक्ष्मी नमः। स्वप्नानुग्रहकारिण्ये नमो नमः। गोलास्य नमः। चन्द्रुडाय नमः। नेत्राय नमः। अयवाहनाय नमः। वज्रसाय नमः। विद्मने मुद्गायुधाय नमः। संसिने नमः। जलनेत्राय नमः। चतुर्बाहुकुमाय नमः। वहिनेत्राय नमो नमः। ॐ चतुर्नाथिने नमः। गरुडाय नमः। दुर्वासिन्याय वाराह्ये नमः। वाराह्ये नमः। वार्ताल्ये नमः। वरागस्याय नमः। वरप्रदाय नमः। वन्दिन्ये नमः। रुद्रिण्ये नमः। अम्बिन्ये नमः। वन्दिन्ये नमः। स्तम्भिन्ये नमः। इत्यादि नमः। दैविक अष्टाविराजिताय नमः। गुरुरूपाय नमः। महादेव्ये नमः। महावीराय नमः। महाद्वितीय नमः। किरातरूपाय नमः। नमः। अन्तःशत्रुनाशिने नमः। परिणामदुर्गामन्ये नमः। परिपाकरुद्धाय नमो नमः। नीलोत्पलाय नमः। विदाय नमः। शिशुष्काय नमः। नारिकेलोदक प्रियाय नमः। शुद्धोदनाय नमः। उच्चाटने नमः। उच्चाटनेस्यै नमः। सोष्णेष्णे नमो नमः। नमः। सोष्णेष्णे नमः। मारण्ये नमः। मारण्ये नमो नमः। मारण्येशे नमः। भीष्णे नमः। उद्याते श्रीसंपाद सरसंपादे श्रीनिग्रहण किरातरूपेण बहुधा वंशङ्करे मातृरूपेण कुम्भीजनासंनिधानं जपध्यान समाराध्य नमः। होमदर्पणाय नमः। गणस्वाकृताय नमः। विष्णुकृताय नमः। महारथाय नमः। उग्रधराय नमः। साराक्षकारूढाय नमो नमः। सोमसूर्याग्निलोचनाय नमः। रोचसिद्ध्यनुपराय नमः। अव्यक्त्यानीश्वरे नमः। परदेवाय नमः। विष्णुसेवाध्ययनं मृत्युभीत्य पर्वजन्यनं जताराम भौरुनाय नमः। विष्णुसंहारकाराय नमः। भक्तरक्षणसंघाय नमः। शत्रुकर्मविनाशिने नमः। कर्म साक्षात् तोर्णवाय नमः। शत्रुमानकारिणे नमः। अश्वारूढाय नमः। रक्ताय नमः। वस्त्रवस्त्राचरणकृताय नमः। जननावश्यकायवासिने नमः। भक्तानुकूलाय नमः। दंष्ट्रान्तकृताय नमः। दुरासाय नमः। भोमप्रादाय नमः। सर्वाभिधाय नमः। गुरुजनोदाय नमः। पञ्चमी नमः। परमेश्वरी नमः। रुद्राय नमः। वाराहिणी नमः। वारादेव्यै नमः। अष्टोत्तर षोडशोपचार पूजां समर्पयामि। वाराही देव्यै नमः। ॐ ग्लौं पञ्चम्यै नमः दण्डनाथाय नमः संकेताय नमः महेश्वराय नमः समय संकेताय नमः वारागिन्यै नमः हर्त्रे नमः शिवाय नमः वार्ताण्ड्यै नमः महाशय नमः अग्नाचक्रे नमः आदिग्ने नमः। इति वाराही द्वादशरामानि సమర్పయామి. పొగడిస్తున్నాను.